सदासाते यजमानो आविर्बह्यहेडमानो वर्णेभ्योदरं समानाय प्रमोदे प्राक्कलशे वर्णमावाहयामे ओं मोह वर्णमावाहयामे ओं मोह वर्णमावाहयामे ओं स्वाहा वर्णमावाहयामि स्थापयामि पूजयामि दक्षिणकलशे ओं दासो तदेवस्तान्ता वेशो अनामिवो भवानः यत्त्वामे तृतन्नो दुषसन्ने दत्तपदे सञ्जोषे दक्षिणकलशे वास्तवर्षं मावाहयामि ओं मोहवास्तवर्षमावाहयामि ओं मोहवास्तवर्षमावाहयामि ओं भूर्भुवस्वास्तवर्षमावाहयामि स्थापयामि पूजयामि उत्तरकलशे ब्रह्मदेवं मावाहयामि ओं ब्रह्मादिज्ञानं पुरस्तात् समदत्तरसेवः समुद्यापमास्याविष्टाशतचौर्णसत्यवः इति उत्तरकलशे ब्रह्माणमावाहयामि ओं मोह ब्रह्माणमावाहयामि ओं मोह ब्रह्माणमावाहयामि ओं स्व ब्रह्माणमावाहयामि स्थापयामि पूजयामि वर्णवास ब्रह्मकलशदेवताभ्यो नमः अथ गंधा अक्षत धूपदीपतांबूलैरभ्यर्चाः तमलपाकुलुंटे तमलपाकुलु వేయండి श्री सीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ओम पुण्याहं दीर्घमाय रसोः शिवापस्सन्तोः सौमनस्य मस्तो सन्तो शिवावः सौमनस्य मस्तो उदयाभिवृश्य अक्षतञ्जारञ्जासो अक्षतान् स्पर्शयित्वा ओम शिवापस्सन्तो कलशेष्वाभिमनद्याः सन्तो शिवापः सौमनस्य मस्तो अक्षतञ्जारञ्जासो अक्षतं स्पर्शयित्वा शिरस्याभिमनद्या शिवापस्सन्तोः कलशेष्वाभिमनद्याः सौमनस्य मस्तो हृदयेऽभिमृश्य अक्षतञ्जारञ्जासो अक्षतान् स्पर्शयित्वा अर्चत प्रार्चत प्रियमेधासो ओचराचन्दपत्रकावत पुनर्नदस्वरार्चत प्रार्चताः अक्षताप्तांदोः गन्धद्वारान्द्रादर्शानि तपष्टाङ्करीष्णो ईश्वरेगं सर्वभूतानां ताभ्योपक्वयसो गन्धाप्तान्तोः सो मङ्गल्यञ्चास्तोः पुष्पाणि पान्तोः सौश्रेयमस्तु ताम्बूलानि पान्तोः ऐश्वर्यमस्तु दक्षिणापान्तोः बौधेयञ्चास्तोः स्वश्रेयमस्तु शान्ति पुष्टि जातो यजमानः यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भा शुभे शोभना प्रवर्तन्ते नमो ओङ्कारमादिं कृत्य भवद्गणज्ञातः पुण्यं पुण्यं वा आचेषेवाच्यता भद्रं कर्णे विष्णुयाम देवाः भद्रं तस्येमाक्षावृत्राः श्रीरङ्गे तुष्ट्वाहं तस्तुरोवेः व्यसेमदेव दम्मदायोः द्रविणोदा द्रविणसहस्रस्या द्रविणोदाराः देवीरवदे मिषन्नद्रविणोदाराः देवी दीर्घमायोः सविता पश्चाताः सविता पुरस्ताः सवितो धरात्ताः सविता सवितासां दीर्घमायोः नमो नमो भवति जायमानो क्रङ्केतुर्षसामेत्यग्रे भागं देवेभ्यो विदधात्र दीर्घमायोः आपोदन्त देवसे दीर्घायित्वा हृदये स्वाहृदा किरीटमन्यमानो जातवेदो उलोकभग्ने तुलस्तनश्रं सुपुत्रेणं वीरवन्तं गोवन्तं रयनं सदे स्वस्ते सन्दासिञ्चामि अमृतमस्यां यस्मै त्वङ्कृते जातवेदो उलोकभग्ने नाम श्रं सुपुत्रेणं वीरवन्तं गोवन्तं रयनं सदे स्वस्ते सन्दासिञ्चामि सा प्रजामृतं दक्षिणकलशमादाय पूर्वकलशे किञ्चित् किञ्चिदुदकं निलीयते शांत समाहितः इति दक्षिणकलशे किञ्चित् यजमानः ब्राह्मणानां मनस्समाधीयतां समाहितमनसस्मः प्रसीदन्तो भवन्तो प्रसन्नास्मान् कुण्डे शान्तिरस्तो पुष्टिरस्तो तुष्टिरस्तो शुद्धिरस्तो अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वच्छमङ्गलमातो कर्म समृद्धिरस्तो पुत्र समृद्धिरस्तो वेद समृद्धिरस्तो शास्त्र समृद्धिरस्तो गृहे धनधान्य ग्रामे धनधान्य समृद्धिरस्तो इष्ट संपदस्तु सर्व संपदस्तु ईशान्यां बहिर्देशे अरिष्ट निरशनमस्तु प्रांगारक बुध बृहस्पति शनि च राहु केतु सोम सहित आद्य पुरोगा सर्वे ग्रहाः नैऋत्यां दिशे नैऋत्य दिक्ಕು ఒక చుక్కేయండి నైరుత్యాం दिशे शाम्यंत घोरानि शाम्यंत पापानि शाम्यंत इदयः मध्य कलशे शुभानि वर्धतां शिवा ऋतवस्तो शिवा भूषयोषधयन्तो शिवा वरस्व अहोरात्रे शिवे स्यातां उत्तरे शुभकर्मण्य विघ्नमस्तु उत्तरोत्तर महापुरुद्रस्तु उत्तरोत्तराः शुभाक्रिय सम्पद्यन्तां अद्यपुरोगा विश्वेदेवा प्रियन्तां महेश्वरे पुरोगा मरुद्गल प्रियन्तां वशिष्ठ पुरोगा ऋषिगणा प्रियन्तां श्रीविष्णु पुरोगाः सर्वे ग्रहा प्रिय सर्वे देवता प्रियतां आदित्य पुरोगा सर्वे ग्रहदां ऋषि अत्यन्तां उस्याचार्य वेद यज्ञ दक्षिणाच प्रियतां ब्रह्मा च ब्राह्मणा च प्रियतां ब्रह्मा विष्णु महेश्वरा च प्रियतां
प्रेताम श्रद्धा मेदे प्रेताम प्रेताम भगवान नारायण प्रेताम भगवान प्रेताम प्रेताम भगवान पिताम प्रेताम भगवान पर्जन्य प्रेताम भगवान स्वामी महातेन सत्यायेता संत पुण्या काले वाचदा ओम उद्गाते वसकुने सामगेते ब्रह्मपुत्राय वातवने सुगंधे सुवे समासे सुमतिर्वे च सर्वतो नस्तगुणे भद्रमापदा विश्वतो नस्तगुणे पुण्यमापदाय जयते प्रत्यर्व्याजयते पुण्येव लक्ष्ये संभाविते पुण्यान् लक्ष्ये संस्कृते यत् पुण्यं नक्षत्रं तत्तत्कुर्वितो वशस्यो यदा वै सूर्यपदेते अथ नक्षत्रं देते यावते तत् सूर्यो गच्छति जङ्गञ्जं पतेते तावत् कुरुस्यात्कारस्य पुण्याय कृते तानि वा एतानि नामानि यम नक्षत्राणि यान्येव देव नक्षत्राणि तेषु कृतत्कारस्य पुण्याय कृते इति अस्याः मम अनुकोण्डि श्री शारदा देवी नवरात्र उत्सवाच्य शुभ कर्मणाः पुण्याहं भवन्तो ब्रुवन्तो पुण्यां कर्मणोतो पुण्याहो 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 स्वस्थये वायु प्रमावै सोमं सस्य भवनस्य स्पदे बृहस्पतिं सर्वागो स्वस्ते स्वस्यात्य सोन्द्रः आत्य उदयनियामत्यै वेदा स्वस्य प्रेन्दे स्वस्य वेदा प्रेन्दे स्वच्छोद्यन्ते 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 स्वस्तेन्दो उद्धस्यवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षोर्षनिमेः स्वस्ति न बृहस्पतिर्जातो अष्टौ देवावसवस्यों यासा चत्रसो देवीरसविस्ता ते यज्ञं पान्तो रसा प्रसवं स्वस्ति अननिमच्यो सह कुटुंबाय शुद्धि वृद्धि अभ्युदय श्री शारदा नवरात्र उत्सवाके शुद्धि कर्मणे वृद्धि कर्मणे अभ्युदय कर्मणे शुद्धि वृद्धि अभ्युदय कर्मणे महाजनानां नमस्कुर्वाणाय आशीर्वचन अपेक्षमाणाय ओम स्वस्ति भवन्तो ब्रुवन्तो आयुष्मदे स्वस्ते आयुष्मदे स्वस्ते आयुष्मदे स्वस्ते आयुष्मदे स्वस्ते ओम स्वस्ति भवन्तो ब्रुवन्तो ओम स्वस्ते तुझे पावकाः अग्निस्तुति व्रततमस्तुते विप्रस्तुते कविते तुझरोजदाउदः उदग्ने सुते स्तवा शुक्लप्राजन्ते हृदे तव ज्योतिगुच्चर्वः येतो ओन्निन्दस्तवामा शुक्लसिद्धे साम्ना आयुःशुद्धाय बुद्ध्यार्वामुक्तङ्गो रक्षाबंधन गौरी देवताभ्यो नमः नमः सर्वेभ्यो सर्वेभ्यो नमः रक्षाबंधन गौरी देवताभ्यो नमः ధ్యాయామి ఇక్కడ కంకణాలు ఉన్నాయి కదా వీటి మీద అక్షతలు వేయండి ధ్యాయామి ధ్యానం సమర్పయామి ఆవాహయామి మళ్ళీ అక్షతలు వేయండి నవరత్నగదిత హేమ దివ్య సింహాసనం సమర్పయామి आदि उपाध्याय हस्तयो अर्घ्याओ मुख्योपचारिक बलोदक शुद्धोदक स्नान समर्पयामि वस्त्रादक्षं उपविधाक्षं समर्पयामि हरिद्रा चूर्णानि पस्पुंग वेण्डि ओम आयने परायणे तुर्वार ओम तवस्मने करदाष्टपुण्डरीकानि समुद्रस्य गुरामहे ओम यागं गरिया श्रीवारी यारागाया सरस्वती इंद्राणि मृणासुप्रे ग्रानि कुंकुम